हरिः ओं सुप्रभातं नमांसि। स्वस्ति सर्वेभ्यः। षड्विंशत्युत्तरद्विसहस्रतमे अब्दे मार्च् मासस्य 21 दिनाङ्कः। कलियुगाब्दः 28-एकशताधिकपञ्चसहस्रं। श्रीपराभवनाम संवत्सरः उत्तरायणं वसन्तऋतुः चैत्रः मासः। सौरमानरीत्या मीनमासस्य 7मं दिनं शुक्लपक्षः। तिथिः तृतीया। वासरः शनिवासरः। नक्षत्रम् अश्विनी। योगः ऐन्द्रः। करणं तैतिलः तदुपरि गरजः। कालस्वरूपस्य भगवतो नारायणस्य परमानुग्रहेण सर्वेषाम् उद्दिष्टकार्यसिद्धिर्भवतु। सर्वेषाम् आयुरारोग्यसौख्यमस्तु। आरब्धकर्माणि शुभपर्यवसायिनी भवन्तु। सत्सङ्गप्राप्तिरस्तु। सर्वे देशसेवासन्नद्धाः दीनानुकम्पायुक्ताः दानशीलाः धार्मिकाश्च सन्तु। शुभदिनम् इति गीर्वाणी।